नमस्कारः सुप्रभातं मित्राणि। अद्य वयं भारतीयभाषाशिक्षणविधीनां विषये चर्चां कुर्मः। भारतीयभाषाशिक्षणं मुख्यतः प्राचीनविधि पुनश्च नवीनविधियोः मध्ये एव अन्तर्भुक्तो भवति। अतः जानीमः प्राचीनविधीनां मध्ये के पद्धतयः सन्ति, नवीनविधिषु के पद्धतयः सन्ति। पुनश्च जानीमः भण्डारकर पद्धति इत्युक्ते का अथवा व्याकरण अनुवाद पद्धति इत्युक्ते का, अत्र के दोषाः सन्ति, अस्यां पद्धत्यां के गुणाः सन्ति। एतेषु सर्वेषु विषयेषु अद्य वयं चर्चाम् अत्र कुर्मः। तर्हि प्रारम्भं कुर्मः भारतीय भाषाशिक्षणविधीनां विषये। इतोपि ततः पूर्वं वक्तुम् इच्छामि। इतः पूर्वं वयं संस्कृतभाषायाः महत्त्वम्, उद्देश्यं, पुनश्च संस्कृतशिक्षणस्य उद्देश्यं, पुनश्च चत्वारि भाषाकौशलानि विषये अपि चर्चां कृतवन्तः। ये एतत् सर्वं न दृष्टवन्तः, उपरि ऐ बटन् मध्ये लिङ्क् अस्ति, तत्र गत्वा द्रष्टुम् अर्हन्ति। अस्माकं भाषाशिक्षणविधिः मुख्यतः द्विधा भवति भारते। एका अस्ति प्राचीनविधिः, पुनश्च अपरा एका अस्ति अप्राचीना अर्थात् नवीना विधिः। प्रारम्भिकसमये प्राचीनविधिमध्ये के पद्धतयः सन्ति पश्यामः। प्राचीनविधिः अर्थात् प्राचीन गुरुकुलेषु मठेषु या पद्धति प्रचलिता आसीत्, सा पद्धति एव प्राचीन विधि नाम्ना एव प्रसिद्ध भवति। अर्थात् प्राचीन गुरुकुलेषु मठेषु कीदृश विधि चलति स्म? परंपरागत विधि, मौखिक विधि, पारायण विधि, प्रश्नोत्तर विधि, कथा कथन विधि, व्याख्या विधि, भंडारकर विधि। अर्थात् प्राचीन भारते परंपरागत विधि, मौखिक विधि एते पद्धतयः एव प्रचलन्तः आसन्, प्रचलन्ति सन्ति एव स्म। अनन्तरं भारते भाषाशिक्षणक्षेत्रे कश्चन महती परम्परा एव परिवर्तिता जाता, यत्र नवीनपद्धत्या अर्थात् नवीनविधीनाम् एव प्रयोगः भारतवर्षे आरम्भः अभवत्। नवीनपद्धतिषु प्रत्यक्षपद्धति, पाठ्यपुस्तकपद्धति, विश्लेषणात्मकविधि, समाहार विधि अथवा संयुक्त विधि एतासां पद्धतीनाम् एव भारते प्रारम्भः जातः। ततः पूर्वं पारंपरिकधारासु अर्थात् प्राचीनधारासु परंपरा विधि, मौखिक विधि, पारायण विधि, प्रश्नोत्तर विधि, कथा कथन विधि, व्याख्या विधि एते सर्वे प्रचलन्ति आसन्। नवीन भारते परिवर्तनं भवति। प्रत्यक्ष विधि, पाठ्यपुस्तक विधि, विश्लेषणात्मक, संश्लेषणात्मक एतादृशानां पद्धतीनां प्रयोगः भवति। अस्माकं कांट्राक्ट टीचर निमित्तं केचन मुख्यपद्धतयः सन्ति। यद्यपि तस्मात् पद्धतिषु अपि प्रश्नाः अपि भवितुम् अर्हन्ति, तथापि वयम् एतेषां पद्धतीनां विषये किञ्चित् अधिकतया विस्तृतरूपेण जानीमः। यथा व्याकरण अनुवाद पद्धति कश्चन महत्त्वपूर्णपद्धतिः भवति। परोक्षपद्धति, प्रत्यक्षपद्धति, आरोह पद्धति, अवरोह पद्धति, अन्वय पद्धति एताः पद्धतयः सन्ति, यासां विषये वयं प्रतिदिनं सामान्यरूपेण किञ्चित् चर्चां कुर्मः। जानीमः अद्य केवलं व्याकरण अनुवाद पद्धति इत्युक्ते का। ततः पूर्वं सामान्य भारतीय शिक्षा व्यवस्था विषये वदामि। पूर्वमेव प्राचीन मठेषु मन्दिरेषु परंपरागत विधिना शिक्षणं प्रचलति स्म। तत्र टोल संस्था अनन्तरमपि सञ्जाता। अपरा एका संस्था आसीत्, द्वितीय प्रकार आसीत् आङ्ग्लमाध्यमेन शिक्षणं। कदा भवति? यदा आङ्ग्लजनाः भारतं प्रति आगच्छन्ति तदा ते भारते आङ्ग्लमाध्यमेन शिक्षणस्य प्रारम्भं कृतवन्तः। प्रथमतया ते आङ्ग्लमाध्यमेन आरम्भः लॉर्ड बंगालराज्ये एव करोति। तदा बंगालराज्ये 1783 तमे वर्षे बंगालराज्ये अस्माकं भारतस्य राजधानी आसीत् कोलकाता नगरं। 1783 तमे वर्षे भारतस्य राजधानी आसीत्। तदा सः प्रारम्भिकसमये बंगाले एव आङ्ग्लमाध्यमेन शिक्षादानस्य प्रारम्भं करोति। तदनन्तरं भारते 30 आङ्ग्लविद्यालयानाम् आरब्धः जातः। अर्थात् 1783 एव कश्चन भारते शिक्षाव्यवस्थायां कश्चन महत्त्वपूर्ण अंशः आसीत्। तदा एव 18 शताब्द्यामेव भारते शिक्षाक्षेत्रे महत् परिवर्तनं सञ्जातः। यतोहि तस्य कारणमासीत् तदा आङ्ग्लजनाः भारते अनुवादपद्धत्याः प्रारम्भं कुर्वन्ति। 1835 तम वर्षे लॉर्ड मेकाल द्वारा
यद् विकसितशिक्षा आसीत् तस्याः विकसितं रूपमेव भवति एव व्याकरण अनुवाद पद्धति। 1835 तमवर्षे तदा लॉर्ड मेकाल महोदय यत् मेकालियो शिक्षा इति वयं वदामः तस्य विकसितं रूपमेव भवति व्याकरण अनुवाद पद्धति। एतस्याः पद्धत्याः विकासः भारते रामकृष्ण गोपाल भण्डारकर महोदय प्रारम्भं करोति। पूर्वं न आसीत्, आङ्ग्लजनाः यदा आगतवन्तः तदापि ते सफलतया व्याकरण अनुवाद पद्धतिं भारते प्रयोगं न कृतवन्तः। भारते एतस्याः पद्धत्याः प्रयोगः रामकृष्ण गोपाल भण्डारकर महोदयः प्रारम्भं करोति। अतः तस्य नाम्ना एव एषा पद्धतिः परवर्ती समये भण्डारकर पद्धतिः नाम्ना अपि भारते प्रचलिता भवति। अग्रे अस्ति व्याकरण अनुवाद विधि विषये डॉक्टर राम गोपाल भण्डारकर महोदय पुस्तकद्वयमपि लिखति। तस्य नाम भवति मार्गोपदर्शिका पुनश्च संस्कृत मंदिरांत प्रवेशिका। पुस्तकद्वयस्य एव सः प्रकाशनं करोति। व्याकरण अनुवाद पद्धतीनां महत्त्वं, गुणाः, दोषाः एतेषां विषये तत्र उल्लिखितः भवति। एकस्य पुस्तकस्य नाम अस्ति मार्गोपदर्शिका, अन्यमेकं पुस्तकमस्ति संस्कृत मंदिरांत प्रवेशिका। पाश्चात्य शिक्षा पद्धत्याः अत्र संपूर्णतया दृश्यते। पाश्चात्य अर्थात् वैदेशिक शिक्षा पद्धति अस्यां पद्धत्यां संपूर्ण रूपेण एव दृश्यते। एतस्य पद्धत्याः नियमः किम् आसीत्? संस्कृतात् आङ्ग्लभाषा पुनश्च आङ्ग्लभाषातः संस्कृतम् अनुवादं करणीयम्। यदा कदापि वयं किमपि विषयं पाठयामः तदा प्रारम्भिकसमये वयं किं कुर्मः? आङ्ग्लभाषायां संस्कृते अस्ति, संस्कृतात् आङ्ग्लभाषां प्रति अनुवादं कुर्मः। इदानीं यदि सः विषयः आङ्ग्लभाषायाम् अस्ति, आङ्ग्लभाषातः पुनश्च संस्कृते अनुवादं करोतु। अनया पद्धत्या एव किं तदा शिक्षादानं प्रचलन्ती आसीत्। यतोहि तदा भारते अपि आङ्ग्लजनाः पठितुम् आरब्धवन्तः। एतस्य पद्धत्याः संस्कृतक्षेत्रे प्रयोगस्य मुख्यकारणं किम् आसीत्? न आङ्ग्लजनाः अपि संस्कृतं पठितुम् इच्छन्ति स्म। अतः तेषां सपि ते संस्कृतं न जानन्ति स्म। ते किं रटनक्रियासु तेषां दक्षता अपि न आसीत्। अतः रामकृष्ण गोपाल भण्डारकरः एतस्याः पद्धत्या एव भारते प्रारम्भं करोति। मुख्यतः लक्ष्यम् आसीत् आङ्ग्लजनानाम् एव शिक्षाग्रहणाय। एतस्य विधिविषये अपि सिब्रम् आप्टे महोदय एकं पुस्तकं लिखितवान्। भण्डारकर पद्धति अथवा व्याकरण अनुवाद पद्धति विषये सिब्रम् आप्टे कश्चन महान् भारतस्य शैक्षिकचिन्तकः आसीत्। सः अपि एकं पुस्तकं लिखति, स्टूडेंट गाइड टू संस्कृत कंपोजिशन। पद्धत्या अनुगुणं कंठस्थीकरणस्य अपेक्षया बोधशक्तेः जागृतीकरणं पुनश्च अभ्यासाय अधिकं बलं ददाति च। एषा पद्धति किं करोति? कंठस्थीकरणस्य अपेक्षया प्राचीन शिक्षादाने किम् आसीत्? कंठस्थीकरणमेव मुख्यमासीत्। तदा कंठस्थीकरणस्य अपेक्षया बोधशक्तेः उन्नतिनिमित्तम् एव पुनश्च अधिकं बलं ददाति स्म, अभ्यासाय अपि अधिकं बलं ददाति स्म। पद्धतिद्वारा प्रारम्भे संस्कृत व्याकरणपाठस्य उदाहरणेन सह व्याख्या भवति स्म। प्रारम्भिकसमये किं भवति स्म? संस्कृत व्याकरणम् उदाहरणमाध्यमेन तस्य व्याख्यां ते कुर्वन्तः आसन्। व्याकरणनियमं पर्याप्तरूपेण अभ्यासं कारयन्ति, अभ्यासाय अपि नूतनशब्दाः ददाति। अर्थात् व्याकरणनियमस्य पर्यायरूपेण नियमान् सह पर्यायरूपेण अभ्यासं कारयन्ति, पुनश्च अभ्यासाय अपि नूतनशब्दान् अपि सः ददाति। अनुवाद शिक्षण पद्धति मुख्यतः चतुर्षु भागेषु विभक्ता भवति। एका अस्ति मातृभाषा विधि, पुस्तक विधि, दुभाषीय विधि, तुलना एवं अनुवाद विधि च। बहुवारं प्रश्नः आगच्छति, भण्डारकर व्याकरण अनुवाद पद्धति कति सोपानानि सन्ति? अत्र उत्तरं वयं 4 इति दातुमपि शक्नुमः। एतः एव चतस्रः एव भाषा अनुवाद शिक्षण विद्याः 4 सोपानानि सन्ति। अस्यां पद्धत्यां के गुणाः सन्ति? अनया विधया स्थूलतः सूक्ष्मं प्रति, सरलतः कठिनं प्रति, ज्ञाततः अज्ञातं प्रति तथा च मनोविज्ञान नियमान् विषये ध्यानं दीयते। अर्थात् स्थूल अर्थात् उदाहरणं प्रारम्भिकसमये अत्र प्रस्तुतं भवति। उदाहरणमिति न अनुवादं
अनुवादविषये अत्र प्रारम्भिकसमये भवति, अनन्तरं मुख्यं भाषां प्रति वयं गच्छामः। अतः स्थूल भवति अत्र अनुवादितभाषा, सूक्ष्मं भवति या कापि भाषा। मातृभाषया कः अपि पाठयितुं समर्थः भवति, किन्तु आङ्ग्लभाषया सर्वे पाठयितुं समर्थः न भवन्ति। मातृभाषाद्वारा अनुवादपद्धतिद्वारा अपि सर्वे संस्कृतं पाठयितुं समर्थाः, किन्तु संस्कृतेन पाठयितुं कष्टकरं भवति। अतः स्थूलतः सूक्ष्मं प्रति, सरलतः कठिनं प्रति, ज्ञाततः अज्ञातं प्रति तथा च मनोविज्ञानिकनियमान् विषये ध्यानं दीयते। अस्य पद्धते पुनश्च मनोवैज्ञानिकनियमाः ये सन्ति तेषां विषये अपि अधिकं ध्यानं भवति। अग्रे अस्ति कठिननियमान् परित्यक्त्वा सरलवर्गीकरणं प्रस्तुतं कुर्वन्ति। अत्र इतोपि किं भवति, कठिननियमान् परित्यक्त्वा अर्थात् परित्यज्य सरलवर्गीकरणं प्रस्तुतं कुर्वन्ति। ये कठिनाः नियमाः सन्ति तान् वयं त्यजामः, तान् त्यक्त्वा सरलरूपेण तस्य अनुवादं कृत्वा वयं छात्रान् बोधयामः। अनया ते विषयान् अवगन्तुं समर्थाः भवन्ति। पुनश्च वदामि, एतस्याः पद्धत्याः प्रारम्भः आङ्ग्लजनानां कृते एव आसीत्, न तु भारतीयानां कृते। दोषाः अस्यां पद्धत्यां कः दोषाः आसन्, यथा उच्चारणः, गतिः, प्रवाहः, पुनश्च साहित्यस्य अभावः आसीत्। यतोहि अनुवादं भवति, अतः उच्चारणमपि विषये तथा ध्यानं वयं न दत्तवन्तः, यतोहि अनुवादद्वारा पाठयामः। पुनश्च भाषाकथने अथवा भाषणे अथवा श्रवणे तथा गतिः अपि न आसीत्, गतिप्रवाहः अपि न आसीत्। अनुवादः भवति स्म, अतः साहित्यस्य अपि अभावः पूर्णरूपेण आसीत्। भाषणं तथा श्रवणस्य तथा विकासः न भवति, यतोहि अनुवादद्वारा भवति, अतः भाषणाय पुनश्च श्रवणाय संस्कृतभाषां तथा अवसरः वयं न प्राप्तवन्तः। यस्मात् कारणात् अस्माकं भाषणे तथा श्रवणे तथा विकासः न अभवत्। व्याकरण अनुवादस्य उपरि अधिकं बलं ददाति। पुनश्च एषा पद्धतिः अनुवादक्षेत्रे अधिकं बलं ददाति स्म। इदानीं केचन अत्यन्तमहत्त्वपूर्णप्रश्नानां विषये अपि वयं चर्चाम् अत्र कुर्मः। ये उत्तरं जानन्ति कामेण्ट् बाक्स् मध्ये अपि लिखन्तु। अधलिखितेषु का प्राचीनतमा विधि? व्याकरण अनुवाद पद्धति, हर्वटीय पंचपद्धति, पाठ्यपुस्तक पद्धति, प्रत्यक्ष पद्धति। मुख्यतः प्रत्यक्ष पद्धति, पाठ्यपुस्तक पद्धति, नवीन शिक्षा पद्धत्याः एव अंशाः सन्ति। हर्वटीय पंचपद्धति अपि नवीन पद्धत्याः एव अंशः भवति, अतः अत्र समुचितम् उत्तरं भवति व्याकरण अनुवाद पद्धति। अधलिखितेषु का प्राचीनतम विधि? वारद्वयं प्रश्नः अभवत्। कदा भारतीय शिक्षा क्षेत्रे महत् परिवर्तनं जातं? भारतीय शिक्षा क्षेत्रे कदा महत् परिवर्तनं भवति? 1635, 1735, 1835, 1935। 1935 तु सम्पूर्ण नूतन पद्धतीनामेव अत्र प्रयोगः भवति। 1635 तमवर्षे अपि आङ्ग्लजनानां भारते एव नूतनरूपेण आगमनं भवति। 1735 तमवर्षे एव आङ्ग्लभाषायाः प्रयोगः भारतीयक्षेत्रे सामयिकरूपेण प्रारम्भः भवति बङ्गप्रदेशे, किन्तु 1835 तमवर्षे एव भारतीयशिक्षाक्षेत्रे महत् परिवर्तनं भवति। गुरुकुलेषु मठेषु कया पद्धत्या शिक्षादानं भवति? गुरुकुलेषु मठेषु कया पद्धत्या? अनुवादपद्धतिः तु तत्र न चलति स्म। हर्वटीय पंचपद्धतिः तु नूतनरूपेण आगच्छति। पाठ्यपुस्तकपद्धतिः अपि न भवति, यतोहि पाठ्यपुस्तकपद्धतिः नूतनपद्धत्याः एव अन्तर्भुक्ता भवति। अतः परम्परागतपद्धतिः एव अत्र समुचितम् उत्तरं भवति। डॉक्टर भण्डारकर मतेन अनुवादपद्धति मुख्यतः कतिविधा? द्विविधा, त्रिविधा, चतुर्विधा, षड्विधा। उत्तरं ये जानन्ति अपि लेखितुम् अर्हन्ति। मुख्यतः व्याकरण अनुवादपद्धति चतुर्विधा भवति। ते वर्तन्ते व्याकरण अनुवाद पद्धति अथवा भण्डारकर पद्धति अथवा भण्डारकर मतेन अनुवाद पद्धति मुख्यतः चतुर्विधा भवति। तथा च वर्तन्ते मातृभाषा विधि, पुस्तक विधि, दुभाषीय विधि, तुलना एवं अनुवाद विधि। एतदेव आसीत् प्राचीन विधि पुनश्च नवीन विधीनां विषये अस्माकं सामान्यं ज्ञानं। पुनश्च वयमपि ज्ञातवन्तः भण्डारकर पद्धति विषये। तर्हि पुनः मिलामः अग्रिमसत्रे, तत्र जानीमः इतोपि भारतीय शिक्षा पद्धतीनां विषये। तावत्पर्यन्तं विरमामि। जयतु भारतं, वदतु संस्कृतं, वन्दे मातरम्। धन्यवादः।